चतुर्थ श्रेणी समस्त भाई भौणी मानू स्वागत अभिनंदन। आज आम चतुर्थ पाठ पढ़ा। मु बही पढ़ुची, समस्ते बही को ध्यान देव। हस्ततः सुधाखंडं पतति, कुतः सुधाखंडं पतति, शबरी नदीतः जलम् आनयति, शबरी कुतः जलम् आनयति, माधवः गृहतः आगच्छति, माधवः कुतः आगच्छति, पर्वततः प्रस्तरः पतति, कुतः प्रस्तरः पतति, पिता कार्यालयतः गच्छति, पिता कुतः गच्छति, पूजकः मन्दिरतः आगच्छति, पूजकः कुतः आगच्छति। तार ओडिया अर्थ कहीदे, समस्त ध्यान देव। हस्ततः सुधाखंडं पतति, तार अर्थ होची हाथरू चकटी पड़ुछि। कुतः सुधाखंडं पतति, केउठारू चकटी पड़ुछि। शबरी नदीतः जलम् आनयति, शबरी नदीरू जल आणुछि। शबरी कुतः जलम् आनयति, शबरी केउठारू जल आणुछि। माधवः गृहतः आगच्छति, माधव घरू आसुछि। माधवः कुतः आगच्छति, माधव केउठारू आसुछि। पर्वततः प्रस्तरः पतति, पर्वतरू पत्थरटी पड़ुछि। कुतः प्रस्तरः पतति, केउठारू पत्थरटी पड़ुछि। पिता कार्यालयतः गच्छति, पिता बा बापा कार्यालयरू जाउछन्ति। पिता कुतः गच्छति, पिता केउठारू जाउछन्ति। पूजकः मन्दिरतः आगच्छति, पूजकटी मन्दिररू आसुछन्ति बा आसुछि। पूजकः कुतः आगच्छति, पूजक केउठारू आसुछन्ति। वर्तमान जा पढ़ाला ताकू लेखुची, समस्ते लेखिब। हस्ततः हस्ततः सुधाखंडं, हस्ततः सुधाखंडं पतति, कुतः कुतः सुधाखंडं, कुतः सुधाखंडं
पिता पिता कुतः गच्छति कुतः गच्छति तापर वाक्य देखिबा पूजकः मंदिरतः आगच्छति पूजकः मंदिरतः आगच्छति पूजकः कुतः आगच्छति कुतः आगच्छति पूजकः कुतः आगच्छति तापरे यार शब्दार्थ गुड़िक लिखिब शब्दार्थ हस्ततः हस्ततः हातरू हस्ततः हातरू सुधाखंडम चौकी सुधाखंडम चौकी चौखड़ी पतती अर्थ पढ़ुची पतती अर्थ पढ़ुची नदीतः नदीरू नदीतः नदीरू आनयति अर्थ आणुची आनयति अर्थ आणुची कुतः अर्थ कौन केउठारू कुतः केउठारू कुतः केउठारू गृहतः घरू गृहतः अर्थ घरू आगच्छति अर्थ आसुची आसुछन्ति पर्वततः पर्वतरू पर्वततः अर्थ पर्वतरू प्रस्तरः अर्थ पत्थरटी कार्यालयतः कार्यालयरू कार्यालयतः अर्थ कार्यालयरू गच्छति अर्थ जाउछन्ति वा जाउछि मंदिरतः अर्थ मंदिरतः अर्थ मंदिररू यही पाठ गुड़ी को समस्ते खातार लिखिदेव आज एतिकी धन्यवाद।